दुष्टवनः पृतना खाण्डयदो अस्माकं सेना अवतु प्रयतो इन्द्र आसानेता बृहस्पतिर्दक्षिणाय जगः पुर एतु सोमाः देवसैनानाम् अविभञ्जतीनां जयन्तेनां मरुतो जन्त्वग्रह्मा इन्द्रस्य विष्णो वरुणस्य राग आदित्यानां मरुतकुं सडवग्रह्मा महामनसा भुवनचवानङ्गो गो देवानां जयतामुदस्ताता उदरखयमघवन्नायुधान् सुपनां मामकानां मनागुंसि उदभित्रहन्वाजिनां वाजिनानुदर्थानां जयन्तां जयन्तु गोकाः अस्माकमिन्द्रः समृते कुदुजे कस्माकं जायि खवस्ता जयन्तो अस्माकं वीरा उतरे भवन्तु अस्मा उदेवा अवता हवेको अमीं खाद्यतं प्रतिलोभयन्ते गृहाणाङ्गान्यपरेहि अभिप्रेर्हे निर्दाहे सौ सौगे रन्धे नामित्रा तमसा सजन्ताम् अवसृष्टा परा पतसरभे ब्रह्म सगुंसिते गजमित्रान् प्रपदे समा मेघां कञ्चनोचिकः प्रेता जयता नर इन्द्रो वा सार्मजतो उग्रावः सन्तु बाहवो नादृशा जता